श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् तृतीयः सर्गः। दशरथेन राम यौवराज्याभिषेकम् प्रत्याविदितो वसिष्ठ तत् संभार संपादनार्थम् सुमन्त्रमादिदेश। संदिष्ट सुमन्त्रेण प्रापितम् रामम् दशरथो यौवराज्याभिषेक निश्चयम् निवेद्य प्राप्तकालम् किञ्चित् उपदिदेश। रामसखाः कौसल्यां रामयौवराज्यप्राप्तिं न्यवेदयन् पुत्रोपदिष्टमवस अवधार्यान्ते पितरं प्रणम्य रामः स्ववासं जगाम। तेषामञ्जलिपद्मानि प्रगृहीतानि सर्वशः प्रतिगृह्य ब्रवीद् राजा तेभ्यः प्रियहितं वचः। अहोस्मि परमप्रीत प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्तमिच्छत इति प्रत्यर्चितान् राजा ब्राह्मणानिदमब्रवीत्। वसिष्ठं वामदेवं च तेषामेवोपशृण्वताम् चैत्रश्रीमानयं मासः पुण्यपुष्पितकाननः। यौवराजाय रामस्य सर्वमेवोपकल्प्यताम्। राज्ञस्त्रुपरते वाक्ये जनघोषो महानभूत्। शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः। वसिष्ठं मुनिशार्दूलं राजा वचनमब्रवीत्। अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवन् सर्वामाज्ञापयितुमर्हसि। तच्छ्रुत्वा भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशाग्रतो राज्ञः स्थितान्युक्तान् कृताञ्जलिम्। सुवर्णादीनि रत्नानि बलीन् सर्वौषधीरपि शुक्लमाल्यानि लाजांश पृथक्च मधुसर्पिषि। अहतानि च वासांसि रथं सर्वायुधान्यपि। चतुरङ्गबलं चैव राजं च शुभलक्षणं। चामरव्यजने क्षोभे ध्वजं छत्रं च पाण्डुरं। शतं च शतकुम्भानां कुम्भानामग्निवर्चसां। हिरण्यशृङ्गमृषभं समग्रं व्याघ्रचर्म च। यत्किञ्चिद्धेष्टव्यं तत्सर्वम् उपकल्प्यताम्। उपस्थापयत प्रातरण्यगारे महीपतेः। अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्निग्भिरर्च्यन्ताम्। धूपैश्च घ्राणाहारिभिः प्रशस्तमन्नं गुणवद्धदिक्षीरोपसेचनं। द्विजानां शतसाहस्रं यत्प्रकाममलं भवेत्। सत्कृत्य द्विजमुख्यानां श्वः प्रभाते प्रदीयताम्। घृतं दधि च लाजश्च दक्षिणाश्चापि पुष्कलाः। सूर्येऽभ्युदितमात्रेक्ष्वो भविता स्वस्तिता वाचनम्। ब्राह्मणाश्च निमन्त्र्यन्तां कल्प्यन्ताम् आसनानि च। आभद्यन्तां पताकाश्च राजमार्गश्च सिच्यताम्। आभद्यन्तां पताकाश्च राजमार्गश्च सिच्यताम्। सर्वे च तालापचरा गणिकाश्च स्वलङ्कृताः। कक्ष्यां द्वितीयामासाद्य तिष्ठन्तु नृपवेश्मनः। देवायत न चैत्येषु सान्न भक्ष्या स दक्षिणाः। उपस्थापयितव्या स्युः
स्यूर्माल्य योग्या पृथक् पृथक् दीर्घासि भद्धा गोधाश सन्नद्ध मृष्टवाससः महाराजांगनं शूरा प्रविशन्तु महोदयं एवं व्यादिश्य विप्रौतु क्रियास्तत्र विनिष्ठितौ एवं व्यादिश्य विप्रौतु क्रियास्तत्र विनिष्ठितौ चक्रतुश्चैव यच्छेषं पार्थिवाय निवेद्य च कृतमित्येव चाभ्रूतामभिगम्य जगत्पतिं यतोक्तवचनं प्रीतौ हर्षयुक्तौ द्विजोतमौ ततः सुमन्त्रं द्युतिमान् राजा वचनमब्रवीत् रामकृतात्मा भवता शीघ्रमानीयतामिति सततेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामं तत्रानयाञ्चक्रे रथनरतिनां वरम् अत तत्र सहासीनास्तदा दशरथं नृपं प्राच्योदीत्या प्रतीच्याश्च दाक्षिणात्याश्व भूमिपाः म्लेच्छाश्चार्याश्च ये चान्ये वनशैलान्तवासिनः उपासाञ्चक्रिरे सर्वे तं देवावासवं यथा तेषां मध्ये स राजर्षिर्मरुतामिव वासवः प्रासादस्थो दशरथो ददर्शायान् अमात्मजं गन्धर्वराजप्रतिमं लोके विख्यातपौरुषं दीर्घबाहुं महासत्त्वं मत्तमातङ्गामिनं चन्द्रकान्ताननं रामं अतीव प्रियदर्शनम् रूपैधार्यै गुणैः पुंसां दृष्टिचित्तापहारिणं धर्माभितप्तापर्जन्यं ख्लादयन्तमिव प्रजाः न ततर्पसमायान्तं पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु राघवं स्यन्दनोत्तमात् पितुः समीपं गच्छन्तं प्राञ्जलिपृष्ठतोन्वत्वगात् असतं कैलासशृङ्गाभं प्रासादं रघुनन्दनः आरुरोह नृपं द्रष्टुं सहसा तेन राघवः स अभिप्रेत्य प्रणतः पितुरन्तिके स प्राञ्जलिरभिप्रेत्य प्रणतः पितुरन्तिके नामस्वं श्रावयन् रामो ववन्दे चरणौ पितुः तं दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः गृह्याञ्जलौ समाकृष्य सस्वजे प्रियमात्मजं तस्मै चाभ्युद्यतं सम्यग्मणिकाञ्जनभूषितं दिदेश राजारुचिरं रामाय परमासनं तथासनवरं प्राप्य व्यदीपयत् राघवः स्वयैव प्रभया मेरुमुदये विमलो रविः तेन विभ्राजिता तत्र सा सभापि व्यरोचत विमलग्रहणक्षत्रा शारदीघोरि विन्दुनां तं पश्यमानो नृपतिस्तुतोष प्रियमात्मजम् अलङ्कृतमिवात्मानम् आदर्शतलं संस्थितं सतं सुस्थितमाभाष्य पुत्रं पुत्रवतां वरः उवाचेदं वचो राजा देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्यां सदृश्यां सदृशः सुतः उत्पन्नत्वं गुणज्येष्ठो मम रामात्मजः प्रियः त्वया यतः प्रजाक्षेमाः स्वगुणैरनुरञ्जिताः तस्मात् त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि कामतत्स्वं प्रहृत्यैव निर्णीतो
गुणवानिति गुणवत्यपि तु स्नेहात् पुत्र वक्ष्यामि ते हितं भूयो विनयमास्थाय भवनित्यं जितेन्द्रियः कामक्रोधसमुत्थानि त्यजस्व व्यसनानि च परोक्षया वर्तमानो वृत्त्या प्रत्यक्षया तथा अमात्यप्रभृति सर्वा प्रजाश्चैवानुरञ्जत रञ्जय कोष्ठागारायुधागारैः कृत्वा सन्निचयान् बहून् इष्टानुरक्तप्रकृतिर्यः पालयति मेदिनीं तस्य नन्दन्ति मित्राणि लब्धवा मृतमिवामराः तस्मात् पुत्रत्वमात्मानं नियम्यैवं समाचर तच्छ्रुत्वा सुहृदस्तस्य रामस्य प्रियकारिणः त्वरिता शीघ्रमागत्य कौसल्यायै न्यवेदयन् सा हिरण्यं च गाश्चैव रत्नानि विविधानि च व्यादिदेश प्रियान् प्रियाकेभ्य कौसल्या प्रमदो दोतमाम् अताभिवाद्य राजानं रतमारुह्य राघवः ययौ स्वं धृतिमद्वेष्म जनौघैः प्रतिपूजितः ते चापि पौरा नृपतेर्वचंस्तान् श्रुत्वा तदा लाभमिवेष्टमाशुः विवेष्टमाशु ते चापि पौरा नृपतेर्वचस्तच्छ्रुत्वा तदा लाभमिवेष्टमाशु नरेन्द्रमामन्त्र्य गृहाणि गत्वा देवान् समाच्छुराभिप्रहृष्टाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे तृतीयः सर्गः।